आयुरारोग्यमैश्वर्यं बुद्धिं कीर्तिं बलं यशः प्रयच्छति सदाशिवः पञ्चवक्त्रप्रसादतः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमः। ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय। ॐ पंचमुखाय सदाशिवाय नमः। पंचवक्त्रं त्रिनेत्रं च चन्द्रार्धकृतशेखरं भस्माङ्गरागसंयुक्तं सदाशिवमहं भजे। पंचवक्त्रं त्रिनेत्रं च पञ्चबाहुं सदाशिवं शूलपाणिं महादेवं ध्यायेत् सर्वार्थसिद्धये। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। पंचवक्त्रं त्रिनेत्रं च चन्द्रार्धकृतशेखरं भस्माङ्गरागसंयुक्तं सदाशिवमहं भजे। पंचवक्त्रं त्रिनेत्रं च पञ्चबाहुं सदाशिवं शूलपाणिं महादेवं ध्यायेत् सर्वार्थसिद्धये। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शिवस्मरणमात्रेण भयशोकविनाशनम् सर्वरोगव्यशमनं सदाशिवप्रसादतः। स्मरणादेव देवस्य विघ्ननाशो भवेत् ध्रुवम्। आयुरारोग्यमैश्वर्यं बुद्धिं कीर्तिं बलं यशः प्रयच्छति सदाशिवः पञ्चवक्त्रप्रसादतः।